विघ्नाटवी हव्यवा विघ्नं व्याळकुळाभिमानगरुडो विघ्नेव पञ्चानन विघ्नातुङ्गगिरि प्रभेदनपवि विघ्नं बुधे बाडवो विघ्नाघौ घन प्रचण्ड पवन विघ्नेश्वर पातु न विघ्नेश्वर पातु नं। ऋग्यज्वादि चतुर्वेदादि पठने पारंगमा ब्राह्मणा जुष्माकं भूषरणा पदकञ्जरजसा नश्यन्ति दिग्पतिनां। नंद त्रिपाठी होता रथकर षडंगिनी दास सत्पथी मिश्र आचार्यादि सुगोत्री क्षत्रियगणा कुर्वन्तु ते मंगलम कुर्वन्तु सदा मंगलम। केतुपप्लव भौम मंदगतयो षष्ठे त्रिसंस्थे शुभा चन्द्रार्कर्वपि तेव तौ च दशमे चन्द्र पुनः सप्तमे। जीव शुक्र नवद्विपञ्चमे गते जुग्मे च सोमात्मज सर्वनवग्रहा उपान्ते सहिते कुर्वन्तु सदा मंगलम्।